आचार्य ईश्वर कृष्ण रचित सांख्यकारिका दुःखत्रयाभिघात जिज्ञासा तदपघातक हेतौ दृष्टेश पार्थ चेन्नैकान्तत्यन्ततो भावात् दृष्टवदानुश्रविकः स हि औषधेऽस्खयातिशयुक्तः तद्विपरीतः श्रेयन् व्यक्त अव्यक्तक विज्ञानात् मूलप्रकृतिरविकृति महादद्याः प्रकृतिविकृतयः सप्त षोडशकस्तु विकार न प्रकृतिर्न विक्रियते पुरुषः दृष्टम् अनुमानम् आप्तवचनं च सर्वप्रमाणसिद्धत्वात् त्रिविधं प्रमाणमिष्टं प्रमेयसिद्धिः प्रवणद्धि प्रतिविशद्ध्यवसायदृष्टं त्रिविधम् अनुमानमाख्यातं तल्लिङ्गलिङ्गपूर्वकम् आप्तश्रुतिराप्तवचनं तु सामान्यतस्तु दृष्टात् अतीन्द्रियाणां प्रतीतिः अनुमानात् तस्मादपि चासिद्धं परोक्षम् आप्तवचनात् सिद्धम् अतिदूरात् समीप्यात् इन्द्रियघातात् मन अनवस्थानात् सक्ष्म्यात् व्यवधानात् अविभावात् समनाभिहाराच्च सक्ष्म्यात् तद् अनुपलब्धिर्नाभावात् कार्यस्तदुपलब्धेः मोहदादि तच्च कार्यं प्रकृतिस्वरूपं विरूपं च असतकारणात् उपादानग्रहणात् सर्वसम्भव अभावात् सक्तस्य सक्तकारणात् कारणभावाच्च सत्कार्यम् हेतुमत् अनित्यम् अव्यापि सक्रियम् अनेकमाश्रितं लिङ्गं सावयवं परतन्त्रं व्यक्तं विपरीतम् अव्यक्तम् त्रिगुणम् अविवेकी विषयः सामान्यम् अचेतनं प्रसवधर्मी व्यक्तं तथा प्रधानं तद्विपरीतस्तथा च पुमान् प्रीत्यप्रीतिविशदात्मकाः प्रकाशप्रवृत्तिनियमार्थाः अन्यान्यविभवाश्रय जननमिथुनवृत्तयश्च गुणाः सत्त्वं लघु प्रकाशकम् इष्टम् उपष्टम्भकं चलञ्च रजः गुरुवर्णकमेव तमः प्रदीपवच्चर्थत वृत्तिः अविवेक्यदेहे सिद्धिः त्रैगुण्यतद्विपर्जय अभवात् कारणगुणात्मकत्वात् कार्यस्य अव्यक्तमपि सिद्धम् भेदानां परिमाणात् समन्वयात् शक्तितः प्रवृत्तेश्च कारणकार्यविभागात् अविभागात् वैश्वरूपस्य कारणम् अस्ति अव्यक्तं प्रवर्तते त्रिगुणतः समुदायाच्च परिणामतः सलिलवात् प्रतिप्रतिगुणाश्रय विशेषात् संघातपरार्थत्वात् त्रिगुणादिविपर्जयात् अधिष्ठानात् पुरुष अस्ति भोक्तृभावात् कैवल्यार्थं प्रवृत्तेश्च जन्ममरणकरणानां प्रतिनियमाद् अयुगपत् प्रवृत्तेश्च पुरुषभोक्तृत्वं सिद्धं त्रैगुण्यविपर्जयाच्चैव तस्माच्च विपर्जयासात् सिद्धं साक्षित्वम् अस्य पुरुषस्य कैवल्यम् अध्यस्थं द्रष्टृत्वम् अकर्तृभावश्च तस्मात् तत्संयोगात् अचेतनं चेतनावदिव लिङ्गं गुणकर्तृत्वे च तथा कर्तेव भवत्युदासीनः पुरुषस्य दर्शनार्थं कैवल्यार्थं तथा प्रधानस्य पङ्गबन्धुवत् उभयोरपि संयोगस्तत्कृतः सर्गः प्रकृतेर्भङ्गस्तत अहङ्कारस्तस्मद्गणश्च षोडशकः तस्मादपि षोडशकात् पञ्चभ्यः पञ्चभूतानि अध्यवसायबुद्धिर्धर्म ज्ञानं विराग ऐश्वर्यं सात्विकम् एतद्रूपं तामसम् अस्मत् विपर्यस्तम् अभिमान अहङ्कारस्तस्माद्विविधः प्रवर्तते सर्गः एकादशकश्च गणस्तन्मात्र पञ्चकश्चैव सात्विक एकादशकः प्रवर्तते वैकृतात् अहङ्कारात् भूतादेस्तन्मात्रः स तामसस्तैजसात् उभयम् बुद्धीन्द्रियाणि चक्षुः श्रोत्ररसघ्राणरसनत्वाख्यानि वाक्पाणिपादपाय उपस्थान कर्मेन्द्रियाण्याहुः उभयात्मकम् अत्र मनः सङ्कल्पकम् इन्द्रियं च साधर्म्यात् गुणपरिणामविषयत्वात् नानात्वं बाह्यभेदाश्च शब्दादिषु पञ्चानाम् आलोचनमात्रमिष्यते वृत्तिः वचनादानविहरणात् सर्गानन्दाश्च पञ्चानां स्वलक्षण्यं वृत्तिस्त्रयस्य शैषा भवति असामान्या सामान्यकरणवृत्तिः प्राणाद्य वायवः पञ्च युगपश्चतुष्टयस्य तु वृत्तिः क्रमशश्च तस्य निर्दिष्टा दृष्टे तथापि अदृष्टे त्रयस्य तत्पूर्विका वृत्तिः स्वां स्वां प्रतिपद्यन्ते परस्पर अकुतहेतुकं वृत्तिं पुरुषार्थ एव हेतुर्न केनचित् कार्यते करणं करणं त्रयोदशविधं तदाहरणधारणप्रकाशकरं कार्यं च तस्य दशधा हार्यं धार्यं प्रकाश्यं च अन्तःकरणं त्रिविधं दशधा बाह्यं त्रयस्य विषयाख्यं साम्प्रतकालं बाह्यं त्रिकालम् आभ्यन्तरं करणम् बुद्धीन्द्रियाणि तेषां पञ्च विशेषा अविशेषाणि वाक् भवति शब्दविषया शेषाणि तु पञ्चविषयाणि सन्तःकरणबुद्धिः सर्वं विषयम् अवगाहते यस्मात् तस्मात् त्रिविधं करणं द्वाराणि शेषाणि एते प्रदीपकल्पाः परस्परविलक्षणगुणविशेषाः कृत्स्नपुरुषस्यार्थं प्रकाश्य बुद्धौ प्रयच्छन्ति सर्वं प्रत्युपभोगं यस्मात् पुरुषस्य साधयति बुद्धिः सैव च विचिनष्टि पुनः प्रधानपुरुषान्तरं सूक्ष्मम्
तन्मात्राणि आविशस्तेभ्यः भूतानि पञ्च पञ्चभ्यः एते स्मृता विशेषाः शान्ता घोराश्च मूढाश्च सूक्ष्ममातापितृजाः सह प्रभूतैस्त्रिधा विशेषाः स्युः सूक्ष्मस्तेषां नियता मातापितृजा निवर्तन्ते पूर्वोत्पन्नम् अशक्तं नियतं महदादिसूक्ष्मपर्यन्तं संसरति निरुपभोगं भावै अधिवासितं लिङ्गम् चित्रं यथा आश्रयते स्थान्वादिभ्यः विना यथाच्छया तद्वद् विना अविशेषै न तिष्ठति निराश्रयं लिङ्गम् पुरुषार्थहेतुकमिदं निमित्तनैमित्तिकप्रसङ्गेन प्रकृतेर्विभुत्वयोगात् नटवद् भवतिष्ठति लिङ्गम् सांसिद्धिकाश्च भावाः प्राकृतिकाः वैकृतिकाश्च धर्माद्याः दृष्टः कर्णाश्रयिणः कार्याश्रयिणश्च कौलद्याः धर्मेण गमनम् ऊर्ध्वं गमनम् अधस्तद् भवति अधर्मेण ज्ञानेन चापवर्गविपर्जयात् इष्यते पन्थः वैराग्यात् प्रकृतिलयः संसार भवति राजसत्रागात् ऐश्वर्यात् अविघात् विपर्यस्तद्विपर्यास एष प्रत्ययसर्ग विपर्ययाशक्तितुष्टिसिद्धाख्याः गुणवैषम्यविमर्दतस्य च भेदास्तु पञ्चाशत् पञ्चविपर्ययभेदा भवन्ति अशक्तिश्च कर्णवैकल्यात् अष्टाविंशतिभेदा तुष्टिर्नवधा अष्टधा सिद्धिः भेदस्तमस अष्टविध महस्य च दशविध महामह तामिश्र अष्टादशधा तथा भवति अन्धता मिश्रः एकादशेन्द्रियवधाः सह बुद्धिवधैः आसक्तिरुद्दिष्टाः सप्तदशवधा बुद्धिर्विपर्जयात् तुष्टिसिद्धीनाम् आध्यात्मिकश्चतस्रः प्रकृति उपादानकालभाग्याख्याः बाह्यविषय उपरमात् पञ्च नवतुष्टय अभिहितः उह शब्द अध्ययनं दुःखविघातस्त्रयः सुहृत्प्राप्तिः दानं च सिद्धय अष्टौ सिद्धेः पूर्व अंकुशस्त्रिविधः न विना भावै लिङ्गं न विना लिङ्गेन भावनिवृत्तिः लिङ्गाख्यभावाख्यस्तस्मात् द्विविधः प्रवर्तते सर्गः अष्टविकल्पद्वैवस्तरीयगयनश्च पञ्चधा भवति मनुष्यश्चैकविधः समासत भौतिकः सर्गः ऊर्ध्वं सत्त्वविशालस्तमविशालश्च मूलतः सर्गः मध्ये रजोविशाल ब्रह्मादिस्तम्भपर्यन्त तत्र जरामरणकृतं दुःखं प्राप्नोति चेतनः पुरुषः लिङ्गस्य अविनिवृत्तस्तस्मात् दुःखं स्वभावेन इत्येष प्रकृतिकृत महदादिविशेषभूतपर्यन्त प्रतिपुरुषविमोक्षार्थं स्वार्थ इव परार्थ आरम्भः वत्स विवृद्धिनिमित्तं क्षीरस्य यथा प्रवृत्त्यापस्य पुरुषविमोक्षनिमित्तं तथा प्रवृत्तिः प्रधानस्य औत्सुक्यनिवृत्त्यर्थं यथा क्रियासु प्रवर्तते लोकः पुरुषस्य मोक्षार्थं प्रवर्तते तद्वत् अव्यक्तं रङ्गस्य दर्शयित्वा निवर्तते नर्तके यथा नृत्यात् पुरुषस्य तथात्मनं प्रकाश्य निवर्तते प्रकृतिः नानाविधैः उपायैः उपकारिणि अनुपकारिणः पुंसः गुणवति आगुणस्य सतः तस्यार्थम् अपार्थकं चरति प्रकृतेः सुकुमारतरं न किञ्चित् अस्ति इति मे मतिर्भवति या दृष्टास्मीति पुनर्न दर्शनम् उपैति पुरुषस्य तस्मात् न बध्यते अद्धा न मुच्यते नापि संसरति कश्चित् संसरति बध्यते मुच्यते च नानाश्रय प्रकृतिः रूपैः सप्तभिरेव तु बध्नाति आत्मनम् आत्मनः प्रकृतिः शैव च पुरुषार्थं प्रति विमोचयति एकरूपेण एवं तत्तभ्यासात् नास्मि न मे नाहम् इति अपरिशेषम् अविपर्यातविशुद्धं केवलम् उत्पद्यते ज्ञानम् तेन निवृत्तप्रसवार्थं वशात् सप्तरूपविनिवृतां प्रकृतिं पश्यति पुरुषः प्रेक्षकवत् अवस्थितः स्वस्थः दृष्टा मया इति उपेक्षकः एक दृष्टा अहम् उपरमति अन्या सति संयोगे अपि त्वयः प्रयोजनं नास्ति सर्वस्य सम्यक् ज्ञानाधिगमात् धर्मादीनाम् अकारणप्राप्तौ तिष्ठति संस्कारवशात् चक्रभ्रमिवत् धृतः शरीरः प्राप्ते शरीरभेदे चरितार्थत्वात् प्रधानविनिवृत्तौ वैकान्तिकम् आत्यन्तिकम् उभयं कैवल्यम् आप्नोति पुरुषार्थज्ञानमिदं गुह्यं परमऋषिणा समाख्यातं स्थित्युत्पत्तिप्रलयश्चिन्त्यन्ते यत्र भूतानाम् एतत् पवित्रम् अग्रं मुनिरासुरैः अनुकम्पया प्रददौ आसुरेरोऽपि पञ्चशिखाय तेन च बहुधा कृतं तन्त्रम् शिष्यपरम्परया आगतम् ईश्वरकृष्णेन चैतद्-आर्याभिः संक्षिप्तम् आर्यमतिना सम्यक् विज्ञाय सिद्धान्तम् औत्तत्यं किल ये अर्थास्ते अर्थाः कृष्णस्य षष्ठीतन्त्रस्य आख्यायिकाविरहिताः परवादो विवर्जिताश्चापि तस्मात् समासदृष्टं शास्त्रमिदं नार्थतस्य परिहीनं तन्त्रस्य बृहत्मूर्तेर्दर्पणसङ्क्रान्तमिव बिम्बम् इति आचार्य ईश्वरकृष्णविरचित साङ्ख्यकारिका सम्पूर्णम्।